भक्तामरप्रणतमौलिमणिप्रभाणा मुद्योतकं दलितपापतमोवितानम् सम्यक् प्रणम्य जिनपादयुगं युगादा वालम्बनं भवजले पततां जनानाम्। ॐ ह्रीं अर्हं नमो अरिहन्ताणं नमो जिणाणं ह्रां ह्रीं ह्रूं ह्रौं ह्रः असियाउसा अप्रतिचक्रे फट् विचक्राय ज्रौं ज्रौं स्वाहा। ॐ ह्रां ह्रीं ह्रूं श्रीं क्लीं ब्लूं क्रीं ॐ ह्रीं नमः स्वाहा। भक्तामरप्रणतमौलिमणिप्रभाणा मुद्योतकं दलितपापतमोवितानम् सम्यक् प्रणम्य जिनपादयुगं युगादा वालम्बनं भवजले पततां जनानाम्। ॐ ह्रीं अर्हं नमो अरिहन्ताणं नमो जिणाणं ह्रां ह्रीं ह्रूं ह्रौं ह्रः असियाउसा अप्रतिचक्रे फट् विचक्राय ज्रौं ज्रौं स्वाहा। ॐ ह्रां ह्रीं ह्रूं श्रीं क्लीं ब्लूं क्रीं ॐ ह्रीं नमः स्वाहा। भक्तामरप्रणतमौलिमणिप्रभाणा मुद्योतकं दलितपापतमोवितानम् सम्यक् प्रणम्य जिनपादयुगं युगादा वालम्बनं भवजले पततां जनानाम्। ॐ ह्रीं अर्हं नमो अरिहन्ताणं नमो जिणाणं ह्रां ह्रीं ह्रूं ह्रौं ह्रः असियाउसा अप्रतिचक्रे फट् विचक्राय ज्रौं ज्रौं स्वाहा। ॐ ह्रां ह्रीं ह्रूं श्रीं क्लीं ब्लूं क्रीं ॐ ह्रीं नमः स्वाहा। भक्तामरप्रणतमौलिमणिप्रभाणा मुद्योतकं दलितपापतमोवितानम् सम्यक् प्रणम्य जिनपादयुगं युगादा वालम्बनं भवजले पततां जनानाम्। ॐ ह्रीं अर्हं नमो अरिहन्ताणं नमो जिणाणं ह्रां ह्रीं ह्रूं ह्रौं ह्रः असियाउसा अप्रतिचक्रे फट् विचक्राय ज्रौं ज्रौं स्वाहा। ॐ ह्रां ह्रीं ह्रूं श्रीं क्लीं ब्लूं क्रीं ॐ ह्रीं नमः स्वाहा। भक्तामरप्रणतमौलिमणिप्रभाणा मुद्योतकं दलितपापतमोवितानम् सम्यक् प्रणम्य जिनपादयुगं युगादा वालम्बनं भवजले पततां जनानाम्। ॐ ह्रीं अर्हं नमो अरिहन्ताणं नमो जिणाणं ह्रां ह्रीं ह्रूं ह्रौं ह्रः
असि आउसा अप्रतिचक्रे फट् विचक्राय ज्रौं ज्रौं स्वाहा। ॐ ह्रां ह्रीं ह्रूं श्रीं क्लीं ब्लूं क्रीं ॐ ह्रीं नमः स्वाहा। भक्तामरप्रणतमौलिमणिप्रभाणा मुद्योतकं दलितपापतमोवितानम् सम्यक् प्रणम्य जिनपादयुगं युगादा वालम्बनं भवजले पततां जनानाम्। ॐ ह्रीं अर्हं नमो अरिहन्ताणं नमो जिणाणं ह्रां ह्रीं ह्रूं ह्रौं ह्रः असि आउसा अप्रतिचक्रे फट् विचक्राय ज्रौं ज्रौं स्वाहा। ॐ ह्रां ह्रीं ह्रूं श्रीं क्लीं ब्लूं क्रीं ॐ ह्रीं नमः स्वाहा। भक्तामरप्रणतमौलिमणिप्रभाणा मुद्योतकं दलितपापतमोवितानम् सम्यक् प्रणम्य जिनपादयुगं युगादा वालम्बनं भवजले पततां जनानाम्। ॐ ह्रीं अर्हं नमो अरिहन्ताणं नमो जिणाणं ह्रां ह्रीं ह्रूं ह्रौं ह्रः असि आउसा अप्रतिचक्रे फट् विचक्राय ज्रौं ज्रौं स्वाहा। ॐ ह्रां ह्रीं ह्रूं श्रीं क्लीं ब्लूं क्रीं ॐ ह्रीं नमः स्वाहा। भक्तामरप्रणतमौलिमणिप्रभाणा मुद्योतकं दलितपापतमोवितानम् सम्यक् प्रणम्य जिनपादयुगं युगादा वालम्बनं भवजले पततां जनानाम्। ॐ ह्रीं अर्हं नमो अरिहन्ताणं नमो जिणाणं ह्रां ह्रीं ह्रूं ह्रौं ह्रः असि आउसा अप्रतिचक्रे फट् विचक्राय ज्रौं ज्रौं स्वाहा। ॐ ह्रां ह्रीं ह्रूं श्रीं क्लीं ब्लूं क्रीं ॐ ह्रीं नमः स्वाहा। भक्तामरप्रणतमौलिमणिप्रभाणा मुद्योतकं दलितपापतमोवितानम् सम्यक् प्रणम्य जिनपादयुगं युगादा वालम्बनं भवजले पततां जनानाम्। ॐ ह्रीं अर्हं नमो अरिहन्ताणं नमो जिणाणं ह्रां ह्रीं ह्रूं ह्रौं ह्रः असि आउसा अप्रतिचक्रे फट् विचक्राय ज्रौं ज्रौं स्वाहा। ॐ ह्रां ह्रीं ह्रूं श्रीं क्लीं ब्लूं क्रीं ॐ ह्रीं नमः स्वाहा। भक्तामरप्रणतमौलिमणिप्रभाणा मुद्योतकं दलितपापतमोवितानम् सम्यक्
प्रणम्य जिनपादयुगं युगादा वालम्बनं भवजले पततां जनानाम्। ॐ ह्रीं अर्हं नमो अरिहन्ताणं नमो जिणाणं ह्रां ह्रीं ह्रूं ह्रौं ह्रः असियाउसा अप्रतिचक्रे फट् विचक्राय ज्रौं ज्रौं स्वाहा। ॐ ह्रां ह्रीं ह्रूं श्रीं क्लीं ब्लूं क्रीं ॐ ह्रीं नमः स्वाहा। भक्तामरप्रणतमौलिमणिप्रभाणा मुद्योतकं दलितपापतमोवितानम् सम्यक् प्रणम्य जिनपादयुगं युगादा वालम्बनं भवजले पततां जनानाम्। ॐ ह्रीं अर्हं नमो अरिहन्ताणं नमो जिणाणं ह्रां ह्रीं ह्रूं ह्रौं ह्रः असियाउसा अप्रतिचक्रे फट् विचक्राय ज्रौं ज्रौं स्वाहा। ॐ ह्रां ह्रीं ह्रूं श्रीं क्लीं ब्लूं क्रीं ॐ ह्रीं नमः स्वाहा। भक्तामरप्रणतमौलिमणिप्रभाणा मुद्योतकं दलितपापतमोवितानम् सम्यक् प्रणम्य जिनपादयुगं युगादा वालम्बनं भवजले पततां जनानाम्। ॐ ह्रीं अर्हं नमो अरिहन्ताणं नमो जिणाणं ह्रां ह्रीं ह्रूं ह्रौं ह्रः असियाउसा अप्रतिचक्रे फट् विचक्राय ज्रौं ज्रौं स्वाहा। ॐ ह्रां ह्रीं ह्रूं श्रीं क्लीं ब्लूं क्रीं ॐ ह्रीं नमः स्वाहा। भक्तामरप्रणतमौलिमणिप्रभाणा मुद्योतकं दलितपापतमोवितानम् सम्यक् प्रणम्य जिनपादयुगं युगादा वालम्बनं भवजले पततां जनानाम्। ॐ ह्रीं अर्हं नमो अरिहन्ताणं नमो जिणाणं ह्रां ह्रीं ह्रूं ह्रौं ह्रः असियाउसा अप्रतिचक्रे फट् विचक्राय ज्रौं ज्रौं स्वाहा। ॐ ह्रां ह्रीं ह्रूं श्रीं क्लीं ब्लूं क्रीं ॐ ह्रीं नमः स्वाहा। भक्तामरप्रणतमौलिमणिप्रभाणा मुद्योतकं दलितपापतमोवितानम् सम्यक् प्रणम्य जिनपादयुगं युगादा वालम्बनं भवजले पततां जनानाम्। ॐ ह्रीं अर्हं नमो अरिहन्ताणं नमो जिणाणं ह्रां ह्रीं ह्रूं ह्रौं ह्रः असियाउसा अप्रतिचक्रे फट् विचक्राय ज्रौं ज्रौं स्वाहा। ॐ ह्रां ह्रीं ह्रूं श्रीं क्लीं ब्लूं
क्रीं ॐ ह्रीं नमः स्वाहा। भक्तामरप्रणतमौलिमणिप्रभाणा मुद्योतकं दलितपापतमोवितानम् सम्यक् प्रणम्य जिनपादयुगं युगादा वालम्बनं भवजले पततां जनानाम्। ॐ ह्रीं अर्हं नमो अरिहन्ताणं नमो जिणाणं ह्रां ह्रीं ह्रूं ह्रौं ह्रः असि औसा अप्रतिचक्रे फट् विचक्राय ज्रौं ज्रौं स्वाहा। ॐ ह्रां ह्रीं ह्रूं श्रीं क्लीं ब्लूं क्रीं ॐ ह्रीं नमः स्वाहा। भक्तामरप्रणतमौलिमणिप्रभाणा मुद्योतकं दलितपापतमोवितानम् सम्यक् प्रणम्य जिनपादयुगं युगादा वालम्बनं भवजले पततां जनानाम्। ॐ ह्रीं अर्हं नमो अरिहन्ताणं नमो जिणाणं ह्रां ह्रीं ह्रूं ह्रौं ह्रः असि औसा अप्रतिचक्रे फट् विचक्राय ज्रौं ज्रौं स्वाहा। ॐ ह्रां ह्रीं ह्रूं श्रीं क्लीं ब्लूं क्रीं ॐ ह्रीं नमः स्वाहा। भक्तामरप्रणतमौलिमणिप्रभाणा मुद्योतकं दलितपापतमोवितानम् सम्यक् प्रणम्य जिनपादयुगं युगादा वालम्बनं भवजले पततां जनानाम्। ॐ ह्रीं अर्हं नमो अरिहन्ताणं नमो जिणाणं ह्रां ह्रीं ह्रूं ह्रौं ह्रः असि औसा अप्रतिचक्रे फट् विचक्राय ज्रौं ज्रौं स्वाहा। ॐ ह्रां ह्रीं ह्रूं श्रीं क्लीं ब्लूं क्रीं ॐ ह्रीं नमः स्वाहा। भक्तामरप्रणतमौलिमणिप्रभाणा मुद्योतकं दलितपापतमोवितानम् सम्यक् प्रणम्य जिनपादयुगं युगादा वालम्बनं भवजले पततां जनानाम्। ॐ ह्रीं अर्हं नमो अरिहन्ताणं नमो जिणाणं ह्रां ह्रीं ह्रूं ह्रौं ह्रः असि औसा अप्रतिचक्रे फट् विचक्राय ज्रौं ज्रौं स्वाहा। ॐ ह्रां ह्रीं ह्रूं श्रीं क्लीं ब्लूं क्रीं ॐ ह्रीं नमः स्वाहा। भक्तामरप्रणतमौलिमणिप्रभाणा मुद्योतकं दलितपापतमोवितानम् सम्यक् प्रणम्य जिनपादयुगं युगादा वालम्बनं भवजले पततां जनानाम्।
ॐ ह्रीं अर्हं नमो अरिहन्ताणं नमो जिणाणं ह्रां ह्रीं ह्रूं ह्रौं ह्रः असि औसा अप्रतिचक्रे फट् विचक्राय ज्रौं ज्रौं स्वाहा। ॐ ह्रां ह्रीं ह्रूं श्रीं क्लीं ब्लूं क्रीं ॐ ह्रीं नमः स्वाहा। भक्तामरप्रणतमौलिमणिप्रभाणा मुद्योतकं दलितपापतमोवितानम् सम्यक् प्रणम्य जिनपादयुगं युगादा वालम्बनं भवजले पततां जनानाम्। ॐ ह्रीं अर्हं नमो अरिहन्ताणं नमो जिणाणं ह्रां ह्रीं ह्रूं ह्रौं ह्रः असि औसा अप्रतिचक्रे फट् विचक्राय ज्रौं ज्रौं स्वाहा। ॐ ह्रां ह्रीं ह्रूं श्रीं क्लीं ब्लूं क्रीं ॐ ह्रीं नमः स्वाहा। भक्तामरप्रणतमौलिमणिप्रभाणा मुद्योतकं दलितपापतमोवितानम् सम्यक् प्रणम्य जिनपादयुगं युगादा वालम्बनं भवजले पततां जनानाम्। ॐ ह्रीं अर्हं नमो अरिहन्ताणं नमो जिणाणं ह्रां ह्रीं ह्रूं ह्रौं ह्रः असि औसा अप्रतिचक्रे फट् विचक्राय ज्रौं ज्रौं स्वाहा। ॐ ह्रां ह्रीं ह्रूं श्रीं क्लीं ब्लूं क्रीं ॐ ह्रीं नमः स्वाहा। भक्तामरप्रणतमौलिमणिप्रभाणा मुद्योतकं दलितपापतमोवितानम् सम्यक् प्रणम्य जिनपादयुगं युगादा वालम्बनं भवजले पततां जनानाम्। ॐ ह्रीं अर्हं नमो अरिहन्ताणं नमो जिणाणं ह्रां ह्रीं ह्रूं ह्रौं ह्रः असि औसा अप्रतिचक्रे फट् विचक्राय ज्रौं ज्रौं स्वाहा। ॐ ह्रां ह्रीं ह्रूं श्रीं क्लीं ब्लूं क्रीं ॐ ह्रीं नमः स्वाहा। भक्तामरप्रणतमौलिमणिप्रभाणा मुद्योतकं दलितपापतमोवितानम् सम्यक् प्रणम्य जिनपादयुगं युगादा वालम्बनं भवजले पततां जनानाम्। ॐ ह्रीं अर्हं नमो अरिहन्ताणं नमो जिणाणं ह्रां ह्रीं ह्रूं ह्रौं ह्रः असि औसा अप्रतिचक्रे फट् विचक्राय ज्रौं ज्रौं स्वाहा। ॐ ह्रां ह्रीं ह्रूं श्रीं क्लीं ब्लूं क्रीं ॐ ह्रीं नमः स्वाहा। भक्तामरप्रणतमौलिमणिप्रभाणा
मुद्योतकं दलितपापतमोवितानम् सम्यक् प्रणम्य जिनपादयुगं युगादा वालम्बनं भवजले पततां जनानाम्। ॐ ह्रीं अर्हं नमो अरिहन्ताणं नमो जिणाणं ह्रां ह्रीं ह्रूं ह्रौं ह्रः असि औसा अप्रतिचक्रे फट् विचक्राय ज्रौं ज्रौं स्वाहा। ॐ ह्रां ह्रीं ह्रूं श्रीं क्लीं ब्लूं क्रीं ॐ ह्रीं नमः स्वाहा। भक्तामरप्रणतमौलिमणिप्रभाणा मुद्योतकं दलितपापतमोवितानम् सम्यक् प्रणम्य जिनपादयुगं युगादा वालम्बनं भवजले पततां जनानाम्। ॐ ह्रीं अर्हं नमो अरिहन्ताणं नमो जिणाणं ह्रां ह्रीं ह्रूं ह्रौं ह्रः असि औसा अप्रतिचक्रे फट् विचक्राय ज्रौं ज्रौं स्वाहा। ॐ ह्रां ह्रीं ह्रूं श्रीं क्लीं ब्लूं क्रीं ॐ ह्रीं नमः स्वाहा। भक्तामरप्रणतमौलिमणिप्रभाणा मुद्योतकं दलितपापतमोवितानम् सम्यक् प्रणम्य जिनपादयुगं युगादा वालम्बनं भवजले पततां जनानाम्। ॐ ह्रीं अर्हं नमो अरिहन्ताणं नमो जिणाणं ह्रां ह्रीं ह्रूं ह्रौं ह्रः असि औसा अप्रतिचक्रे फट् विचक्राय ज्रौं ज्रौं स्वाहा। ॐ ह्रां ह्रीं ह्रूं श्रीं क्लीं ब्लूं क्रीं ॐ ह्रीं नमः स्वाहा। भक्तामरप्रणतमौलिमणिप्रभाणा मुद्योतकं दलितपापतमोवितानम् सम्यक् प्रणम्य जिनपादयुगं युगादा वालम्बनं भवजले पततां जनानाम्। ॐ ह्रीं अर्हं नमो अरिहन्ताणं नमो जिणाणं ह्रां ह्रीं ह्रूं ह्रौं ह्रः असि औसा अप्रतिचक्रे फट् विचक्राय ज्रौं ज्रौं स्वाहा। ॐ ह्रां ह्रीं ह्रूं श्रीं क्लीं ब्लूं क्रीं ॐ ह्रीं नमः स्वाहा।